Welcome to EPG Pathshala. EPG Pathshala पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं व्याहरति प्रोफेसर् किशोरचन्द्र पाढी। इदं त्रयोदशपत्रं लघुशब्देन्दुशेखरस्य कारकप्रकरणम् आश्रित्य चर्चा प्रचलति। अधुना नमः स्वस्ति स्वाहा स्वधा अलम वसत् योगाच्च इति सूत्रं समाश्रित्य व्याख्यानं क्रियते। आदौ पाठस्य मुख्यांशः नमः स्वस्ति इत्यस्य उदाहरणानि नमस्करोति देवान् इत्यत्र कथं चतुर्थी न भवति इति शंका, अत्र समाधानम् उपपद विभक्तेः इति परिभाषा वाचनिकी, अलम् इति पर्याप्त्यर्थग्रहणं, मन्यकर्मणि इत्यस्य तात्पर्यं, न त्वां तृणाय मेने इत्यस्य वाक्यस्य साधुत्व प्रदर्शनम्। आदौ उपक्रमः। नमः स्वस्ति स्वाहा स्वधा अलम वसट् योगाच्च इति सूत्रेण चतुर्थी विभक्तिः विधीयते। इयं चतुर्थी विभक्तिः उपपद विभक्तिः, क्रियायाः संबंधो नास्ति अत्र। पदनिमित्तिका इयं विभक्तिः उपपद विभक्त्या संबंध सामान्यम् अवगम्यते। संबंध विशेष बोधस्तु प्रकरण पर्यालोचनेन ज्ञायते। कारक विभक्त्या तु कर्मादि संबंध विशेषस्य झटिति बोध भवति। अधुना सूत्रार्थः विविच्यते। नमश्च स्वस्तिश्च स्वाहा च स्वधा च अलम च वषट् च इति विग्रहे इतरेतर योग द्वंद्व समासे नमः स्वस्ति स्वाहा स्वधा अलम वषडः तेषां योगः नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगः तस्मात् इति चतुर्थी संप्रदाने इति सूत्रात् चतुर्थी पदम् अनुवर्तते। योग शब्दस्य प्रत्येकं संबंधः, अतः एभिः षड्भिः पदैः योगे चतुर्थी विभक्तिः विधीयते। नमनं नमः, स्वस्ति शब्दो अव्ययम्, मंगलार्थको यम शब्दः, स्वाहा हुतभृक्प्रिया, स्वधा पितृदाने, अलम शब्दः अनेकार्थः, अलम भूषण पर्याप्ति शक्तिवारण वाचकात्, अत्र तु पर्याप्त्यर्थकस्य अलम शब्दस्य ग्रहणं भवेत्। देवहवीर्दाने वषट् इति अस्य सूत्रस्य उदाहरणं प्रस्तूयते। नमः पदस्य उदाहरणं हरये नमः, हरिम् उद्दिश्य नमस्कारो विधीयते, हरिसंबंधी नमस्कारः। अत्र प्राप्तां षष्टिं बाधित्वा चतुर्थी विभक्तिः विधीयते। अत्र नमः पद योगे नमः स्वस्ति स्वाहा स्वधा अलम वषट् योगाच्च इति सूत्रेण हरिशब्दस्य चतुर्थी विभक्तिः। स्व अवधिक उत्कर्ष प्रकारक ज्ञानानुकूल व्यापारः नमस्कारः, नमस्कर्ता जानाति तद अपेक्षया श्रीहरिः उत्कृष्टः इति। स्वस्ति पदस्य उदाहरणं भवति प्रजाभ्यः स्वस्ति इति। स्वस्ति शब्द योगे प्रजाभ्यः इत्यत्र चतुर्थी विभक्तिः। कल्याणार्थक स्वस्ति शब्दो अव्यय संज्ञकः। भविष्य पुराणे स्वस्ति शब्दो अनव्ययोपि दृश्यते। स्वाहा पदस्य उदाहरणं भवति अग्नये स्वाहा। अग्निदेवम् उद्दिश्य हविर्दानो मन्त्रो विधीयते। स्वधा पदस्य उदाहरणं पितृभ्यः स्वधा। पितॄन् उद्दिश्य यत् विधिना दीयते तत्र स्वधा शब्दस्य प्रयोगः क्रियते। स्वधा शब्दयोगे पितृशब्दात् चतुर्थी विभक्तिः। अलम् पदस्य उदाहरणं दैत्येभ्यो प्रभुः अलम्, समर्थ इत्यर्थः। अलम् पदयोगे दैत्यशब्दात् चतुर्थी। वषट् पदस्य उदाहरणम् इन्द्राय वषट् इति। परमैश्वर्यवान् इन्द्रः तं देवम् उद्दिश्य हविषोदानं तत्प्रीतये सम्पाद्यते यजमानेन। अत्र वषट् शब्द योगे इन्द्र शब्दात् चतुर्थी। नमस्करोति देवान् इत्यत्र कथं चतुर्थी न भवतीति शङ्का गच्छति। नमस्करोति देवान् इति वाक्ये नमः पदयोगे देवशब्दात् चतुर्थी विभक्तिः स्यात्, किन्तु अत्र द्वितीया विभक्तौ प्रयोगः भवति। अतएव कथं न चतुर्थी इति शङ्का आगच्छति। अत्र समाधानं क्रियते। नमस्करोति देवान् इत्यत्र क्रुधात्वर्थ नमस्कार क्रिया निरूपित फलाश्रयत्वात् देवशब्दस्य कर्मसंज्ञा प्राप्ता, अतः द्वितीया विभक्तिः। नमः पदयोगे चतुर्थी प्राप्ता। उपपद विभक्तेः कारक विभक्तेर्बलीयसी इति परिभाषया कारक विभक्तेः बलवत्वात् द्वितीया विभक्तिः भवति। यतो हि द्वितीया भवति कारक विभक्तिः, चतुर्थी भवति उपपद विभक्तिः। नमस्करोति देवान् इत्यत्र उपपद परिभाषाश्रयणं न युक्तम् इति शङ्का उदेति। नमस्करोति देवान् इत्यत्र युगपत् द्वितीया चतुर्थ्योः प्राप्तिर्न भवति। नमः पदयोगे चतुर्थी प्राप्नोति। क्रुधात्वर्थ नमस्कारान्वय विवक्षया द्वितीया प्राप्नोति। युगपत् द्वयोः प्राप्ति अभावात् उपपद विभक्तेः कारक विभक्तिः बलीयसी इति परिभाषाश्रयणं न युक्तम् इति शङ्का उदेति। अत्र समाधानं क्रियते। वस्तुतः नमस्कार रूपार्थः नमः पदवाच्यः क्रुधातुवाच्यश्च। नमः पदं द्योत्यतया वाच्यं, क्रुधातुः शक्यतया वाच्यः। अनयोः यानैव भेदः। निपातानां द्योतकत्वेन नमः पदस्य एव क्रुधात्वर्थ नमस्कार द्योतकत्वं, देवशब्दस्य एकदैव नमस्कार धात्वर्थ घटक नमः पदेन संपूर्ण नमस्कार रूप क्रियया च अन्वय सत्वेन विभक्तिद्वयस्य प्राप्तिर्संभवति। यदि यत्र नमः पदस्य एव नमस्कारार्थ प्रतिपादकत्वं तत्रैव चतुर्थी इति स्वीक्रियते, तर्हि नमस्करोति देवान् इत्यत्र चतुर्थी विभक्तेः प्राप्तिरेव नास्ति। उपपद विभक्तेः कारक विभक्तिर्बलीयसी इति अन्तरङ्गमूलिका परिभाषा इति केचन वदन्ति। उपपद विभक्तेः कारक विभक्तेर्बलीयसी इति परिभाषा अन्तरङ्गमूलिका इति कयटेन प्रतिपादितम्। पूर्वं धातुः साधनेन युज्यते इति पक्षे क्रियाकारकसम्बन्धस्य पूर्वोपस्थितित्वात् अन्तरङ्गत्वं, तन्निमित्ता विभक्तिः क्रियाकारकभावसम्बन्धनिमित्ता अन्तरङ्गा, अतः अन्तरङ्गत्वात् कारकविभक्तिः बलीयसी। उपपदार्थेन यत्किञ्चित् क्रियाकारकभावमूलकः सम्बन्धः वर्तते, अतः उपपदविभक्तिसम्बन्धनिमित्ता विभक्तिः बहिरङ्गा भवति। एतत् कथनं तु अन्तरावन्तरेण सूत्रे भाष्ये स्पष्टं भवति। तत्र हि भाष्ये अन्तरा त्वां मां च कमण्डलुः इत्यत्र द्वितीयापत्तिवारणाय अन्तरावन्तरेण युक्तानाम् अप्रधानवचनं कर्तव्यम् इति आशङ्क्य, यदा प्रोक्तं न कर्तव्यम् इति आशङ्क्य तदा प्रोक्तं न कर्तव्यं तद्वचनम् उपपदविभक्तेः कारकविभक्तिर्बलीयसीति कमण्डलुपदात् प्रथमा भविष्यति। सा च अन्तरङ्गा क्रियाकारक सम्बन्धस्य अन्तरङ्गत्वात्। उपपदार्थेन तु क्रियाकारक सम्बन्धः इति तन्निमित्ता बहिरङ्गा विभक्तिः, अतः अन्तरङ्गत्वात् आदौ द्वितीया भवति। ततः नमस्करोति देवानिति उपपत्तिः स्यात्। तदनन्तरं नमः पदार्थस्य देवपदार्थेन साकम् अन्वयविवक्षायां नमः स्वस्ति सूत्रेण चतुर्थी विभक्तिः भवति। अतः युगपत् द्वितीया चतुर्थ्योः प्राप्त्यभावात् नमस्करोति देवानित्यत्र उपपदविभक्तेः इति न्यायस्य विषयता न भवति इति केचन प्रतिपादयन्ति। उपपद विभक्तेः कारकविभक्तेर्बलीयसी इति परिभाषा वाचनिकी इति केचन कथयन्ति। भाष्ये इयं परिभाषा वचनरूपेण पठिता, अतः इयं वाचनिकी एव। नमो वरिवश्चित्तङ्गः क्यच् इति सूत्रे भाष्ये नमसः क्यच् प्रत्यये द्वितीया नोपपद्यते, अतः नमस्यति देवानिति प्रयोगो न भविष्यति। यतोहि नमः शब्दयोगे चतुर्थी विधीयते इति आशंक्य उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति परिभाषया द्वितीया विभक्तेः विधानं कृतम्। सहयुक्ते अप्रधाने इति सूत्रेपि सहयुक्ते अप्रधानवचनार्थ अनर्थकम् उपपदविभक्तेः कारकविभक्तेर्बलीयस्त्वात् अन्यत्रापीति भाष्ये उक्तम्। एवं च नमस्यति देवानित्यत्र नमः पदस्य नमस्कारार्थवाचकत्वात् इयं वाचनिकी। नमः स्वस्ति सूत्रे संबंध विशेषस्य अनुपादानात् उभयोः द्वितीया चतुर्थ्योः प्राप्तौ सत्यां परत्वात् चतुर्थी प्राप्ता, अतः उपपद विभक्तेः कारक विभक्तेर्बलीयसीति परिभाषा स्वीकर्तव्या। यदि इयं परिभाषा अन्तरङ्गमूलिका स्यात् तदा भाष्यकारस्य द्वितीया विधानम् असंगतं स्यात्। अतः इयं परिभाषा वाचनिकी न तु अन्तरङ्गमूलिका इति नागेशस्य सिद्धान्तः। उपपद विभक्तेः कारक विभक्ति बलीयसी इति परिभाषा। प्रधान अप्रधान न्यायमूलिका इति केचन प्रतिपादयन्ति। उपपद विभक्तेः कारक विभक्तेर्वलीयसी इति परिभाषा प्रधान अप्रधान न्यायमूलिका इति प्रधानीभूत क्रिया संबंध निमित्तकत्वेन कारक विभक्तीनां बलवत्वं स्वाभाविकम्। प्रधान अप्रधानयोः प्रधाने कार्य संप्रत्यये इति न्यायसिद्धम्। वस्तुतः एतन्मतं समीचीनं न प्रतिभाति। नमस्यति देवानित्यत्र नमस्पदार्थस्य नमस्य धात्वर्थस्य द्वयोः प्राधान्यं वर्तते। एवं च नमस्यति देवानित्यत्र चतुर्थी वारणाय अस्याः परिभाषायाः उपन्यासः कृतः भाष्यकृता। तस्य भाष्यस्य असंगतिः स्यात्। अतः इयं न्यायमूला परिभाषा नास्ति। अधुना कारक विभक्तित्वं निरूप्यते। कारक विभक्तित्वं च क्रियाजनकत्व समानाधिकरण कर्त्रादि षट्क अन्यतमार्थत्वम् इति नागेशेन उक्तम्। अर्थात क्रियाजनकत्वे सति कर्त्रादि षट्केषु अन्यतमत्वं कारक विभक्तित्वं। नमस्यति देवान् नमस्करोति देवान् इत्यत्र क्रियाकारक भावेन अन्वितत्वात् कर्मत्वाधिकरणत्वात् कर्त्रादि षट्केषु कर्मणः वर्तमानत्वात् द्वितीया कारक विभक्तिः। नमः योगे नमः स्वस्ति इति सूत्रेण विहिता चतुर्थी विभक्तिः यद्यपि क्रियान्वयमूलिका तथापि कर्त्रादि षट्क अन्यतमार्थ अभावात् न कारक विभक्तिः। पुत्रेण सहागतः पिता इत्यत्र प्रथमयाः कारक विभक्तित्वं नास्ति इति शंका। पुत्रेण सहागतः पिता इत्यत्र आगतः इति क्रियापदं वर्तते। अत्र क्तप्रत्ययेन कर्ता उक्तः। यतोहि गम धातोः कर्तरि क्तप्रत्ययो विहितः। कर्तृत्वस्य उक्तत्वात् कर्त्रादि षट्क अन्यतमादिकरणत्वाभावात् प्रथमयाः कारक विभक्तित्वं नास्ति इति शंका उदेति। अत्र समाधानं प्रस्तूयते। प्रथमयाः अपि क्रियाजनकत्वात् पुत्रेण सहागतः पिता इत्यादौ तृतीयां बाधित्वा उपपद विभक्तेः इति अनया परिभाषया पितृशब्दात् प्रथमा विभक्तिं साधयित्वा सहयुक्ते अप्रधाने इति सूत्रे अप्रधानग्रहणं प्रत्याख्यातं भाष्यकृता। प्रकृतस्थले यद्यपि क्तप्रत्ययेन कर्तृत्वम् उक्तं तथापि अनुद्भूतकर्तृत्वं पितरि वर्तते एव। यथा द्वौ इति पदे द्विप्रकृतेः औप्रत्ययस्य च पृथक् पृथक् द्वित्वार्थः वर्तते, परन्तु द्वौ पदे द्वित्वस्य आवृत्तिः न भवति। तथैव देवदत्तः पचति इति वाक्ये तिङ् प्रत्ययस्य देवदत्त शब्दस्य च अर्थः कर्ता, परन्तु कर्तृद्वयस्य बोधो न भवति। देवदत्ता भिन्न एककर्ता इति बोध भवति। नमस्करोति देवान् इत्यस्य साधुत्व प्रदर्शनम् स्वनिष्ठ उत्कृष्टत्व प्रकारक बोधः तदनुकूल व्यापारः नमस्कारः। स्वं नमस्कारकर्ता। तन्निष्ठः यः उत्कृष्टत्वप्रकारकबोधः अर्थात् अयं मदपेक्षया उत्कृष्टः इति ज्ञानरूपफलाश्रयः देवः। अतः देवस्य कर्मसंज्ञायां द्वितीया विभक्तिर्भवति। एवं च नमस्करोति देवानिति प्रयोगस्य उपपत्तिर्भवति। नमः पदस्य साक्षात् प्रभृतिगणे पाठात् अथवा ऊर्जादिगणे पाठात् तस्य गतिसंज्ञा भवति। तथा च नमस्पुरुषोः गत्वः इति सूत्रेण नमः पदस्य विसर्गस्य सत्वं भवति। एवं च नमस्करोति इति पदं निष्पन्नम्। अलम् इति पर्याप्त्यर्थग्रहणम् इति सिद्धान्तकौमुद्यां लिखितमस्ति। अस्याः पङ्क्तेः आशयम् उपस्थापयामि। सूत्रे अलं पदं वर्तते, तस्य योगे चतुर्थी विधीयते, परन्तु न केवलम् अलं पदयोगे चतुर्थी, अपितु अलम् अर्थपदयोगेपि चतुर्थी इत्यर्थः। यद्यपि अलं शब्दस्य बहवो अर्थाः सन्ति, तथापि अत्र सूत्रे पर्याप्त्यर्थक अलं शब्दः गृह्यते। अतः पर्याप्ति शब्द समानार्थक सर्व शब्दानाम् अत्र ग्रहणं नान्येषामिति व्याख्यानात् अनुमीयते। तेन दैत्येभ्यो हरिः अलं प्रभुः समर्थः शक्तः इति प्रयोगः साधुः। प्रभ्वादियोगे षष्ट्यपि भवति इति लिखितस्य आशयः। प्रभ्वादियोगे चतुर्थी षष्ठी च भवति। अत्रार्थे तस्मै प्रभवति स एषां ग्रामणिः इति पाणिनिसूत्रं प्रमाणम्। सूत्रकारस्य पाणिनेः प्रवृत्तिः एतद् ज्ञापयति। तस्मै प्रभवति संतापनादिभ्यः इति सूत्रे प्रभवति शब्दस्य योगे तस्मै इत्यत्र चतुर्थी विभक्तिः विहिता। एवं च स एषां ग्रामणिः इति सूत्रे ग्रामणी शब्द योगे एषाम् इत्यत्र षष्ठी विभक्तेः प्रयोगः कृतः पाणिनिना। अतएव शिशुपालवध महाकाव्ये प्रभुवोर्भूषर्भुवनत्रयस्य इति सिद्ध प्रयोग विहितः। प्रभुः बुभुषुः भुवनत्रयस्य इत्यत्र प्रभुशब्दयोगे भुवनत्रयस्य इत्यत्र षष्ठी विहिता। सूत्रे चकारग्रहणस्य फलं विवेच्यते। अत्र सूत्रे चकारः पुनः विधानार्थ अर्थात बाधक बाधनार्थ। नमः प्रभृति शब्द योगे चतुर्थी एव स्यात्, न तु अन्या कापि विभक्तिः इति बोधनाय सूत्रे चकार ग्रहणं कृतम्। शुभाशंसन रूप आशीर्वाद विवक्षायां चतुर्थी च आशिष्य जुष्म मद्र भद्र कुशल सुखार्थ हितैः इति सूत्रेण षष्ठी अपि विधीयते। नमः स्वस्ति इति सूत्रेण चतुर्थी एव भवति। अतः स्वस्ति गोभ्यो भूयात् इत्यत्र गोभ्यो इति पदे स्वस्ति योगे चतुर्थी प्राप्नोति षष्ट्यपि, परन्तु चतुर्थी चाशिषि इति सूत्रं परत्वात् नमः स्वस्ति इति चतुर्थीं बाधित्वा षष्ठी प्राप्नोति गोशब्दात्। परन्तु नमः स्वस्ति इति सूत्रे चकारग्रहणात् प्राप्तां षष्ठीं पुनः बाधित्वा षष्ठी सम्पादयति। अतः बाधक बाधनार्थं सूत्रे च ग्रहणं कृतम्। अधुना पाठस्य सारांशः उपस्थाप्यते। नमः स्वस्ति इति विधिसूत्रम्। नमः प्रभृति शब्दयोगे चतुर्थी विभक्तिः विधीयते। इयं चतुर्थी भवति उपपदविभक्तिः। उपपदविभक्तेः कारकविभक्तेर्बलीयसी इति परिभाषा स्वीकृता। इयं परिभाषा भाष्यकृता वचनरूपेण पठिता, अतः वाचनिकी। केषाञ्चित् मते इयं परिभाषा अन्तरङ्गमूलिका, केषाञ्चित् मते इयं परिभाषा प्रधान अप्रधान न्यायमूलिका। वस्तुतः इयं वाचनिकी इति सिद्धान्तः, अन्यथा भाष्यसङ्गतिः स्यात्। नमस्करोति देवान् नमस्यति देवान् इत्यत्र कारकविभक्तेः बलवत्वात् द्वितीया भवति। नमः योगे चतुर्थी न भवति। क्रियाजनकमात्र विभक्तित्वं कारकविभक्तित्वं, पदम् आश्रित्य उत्पद्यमाना विभक्तिः उपपदविभक्तिः। सूत्रे अलं पदेन पर्याप्ति शब्द समानार्थक शब्दानां ग्रहणं, प्रभु प्रभृति शब्द योगे षष्ठी विभक्तिरपि भवति। प्रभु शब्द योगे चतुर्थी विधाने तस्मै प्रभवतीति पाणिनिसूत्रं प्रमाणम्। षष्ठी विधाने स एषां ग्रामणः इति सूत्रं प्रमाणम्। नमः स्वस्ति सूत्रे चकारग्रहणं बाधक बाधनार्थम्, अतः स्वस्ति गोभ्यो भूयात् इत्यत्र प्राप्तां षष्ठीं बाधित्वा चतुर्थी विहिता। अधुना यत् अपरं सूत्रं वर्तते मन्यकर्मणि अनादरे विभाषा अप्राणिषु इति, तद्विषये चर्चा क्रियते। आदौ उपक्रमः, विधिसूत्रम् इदम्, अनेन सूत्रेण विकल्पेन चतुर्थी विधीयते, कर्मणः स्थाने चतुर्थी भवति। दिवादिगणीय मन धातुः कर्मणि द्वितीया भवति, परन्तु अत्र सूत्रे तस्य कर्मणः द्वितीया चतुर्थी अपि भवति, किन्तु सर्वत्र न भवति। अनादरार्थगम्यमाने प्राणि भिन्न अनभिहित कर्मणि एव विकल्पेन चतुर्थी विधानाय पाणिनेः अयं प्रयासः। सूत्रार्थः उपस्थाप्यते। मन्यस्य कर्म मन्यकर्म, तस्मिन् मन्यकर्मणि षष्ठी तत्पुरुष समासः, न आदरः अनादरः, तस्मिन् अनादरे नय तत्पुरुष समासः, न प्राणिनः अप्राणिनः, तेषु अप्राणिषु, अप्राणिषु नाम प्राणिभिन्नेषु, अनादरः इत्यत्र विरुद्धार्थकः नय, तेन तिरस्कारार्थकः स्वीकृतः, न तु आदराभावः इति। चतुर्थी संप्रदाने इति सूत्रात् चतुर्थी पदम् अनुवर्तते। तथा च प्राणिवर्जे मन धातोः कर्मवाचकात् शब्दात् तिरस्कार रूपार्थे प्रतीयमाने विकल्पेन चतुर्थी स्यात् इति सूत्रार्थः। चतुर्थी अभावे कर्मणि द्वितीया इति द्वितीया भवति। मन्यकर्मणि इत्यस्य तात्पर्यं विविच्यते। पाणिनीय व्याकरणे मन ज्ञाने मनु अवबोधने इति धातुद्वयम् अस्ति। मन ज्ञाने इति दिवादिगणीय धातु, मन अवबोधने इति अनादिगणीय धातु। सूत्रे मन्य इति स्यन् विकरण घटित निर्देशः कृतः। दिवादिभ्यः स्यन् इति सूत्रेण दिवादिगणे पठितेभ्यः धातुभ्यः स्यन् विधीयते। तेन अत्र दिवादिगणीय मन् धातुः गृह्यते। अतः दैवादिक मन् धातु योगे अनेन सूत्रेण विकल्पेन चतुर्थी भवति। मन्यकर्मणि इत्यस्य दैवादिक मन् धातोः यत् कर्म तस्मिन् इत्यर्थः। सूत्रस्य उदाहरणं प्रस्तूयते। न त्वां तृणं मन्ये तृणाय वा इति। तृणं भवति पशूनां भोजनकर्म। अहं त्वां तृणं पशुखाद्यत्वात् अतीव तुच्छं वस्तु तृणम् अपि न मन्यते इति अर्थः। अनेन तिरस्कृतिः प्रतीयते। तृणं प्राणिभिन्नं वर्तते। मन् धातोः कर्मद्वयम् अस्ति, तृणं त्वामिति। अत्र वाक्ये त्वां यद्यपि मन् धातुः कर्म, किन्तु तत्र तिरस्कारार्थः न गम्यते। अतः युष्मत्पदे चतुर्थी न भवति। अतः तृणशब्दात् मन्यकर्मणि अनादरे इति सूत्रेण चतुर्थी विभक्तिः भवति। पक्षे कर्मणि द्वितीया तृणम् इति। चतुर्थी विधाने अहं त्वां तृणाय मन्ये इति, द्वितीया विधाने तु अहं त्वां तृणमन्ये इति वाक्यद्वयं सिद्धम्। तृणाय मत्वा रघुनन्दनोऽपि इत्यत्र कथं चतुर्थी इति शङ्कायाति। तिरस्कारार्थे प्रतीयमाने मन्धात्वर्थ क्रिया निरूपित कर्मणि चतुर्थी भवति। अत्र तिरस्कार रूपार्थबोधाभावात् कथं चतुर्थी विहिता इति शङ्का आगच्छति। अत्र समाधानं क्रियते। तृणाय मत्वा रघुनन्दनोऽपि बाणेन दक्षः प्रधानात् निरास्यत् इति भट्टिकाव्ये वर्तते। अत्र तृणाय मत्वा इति चतुर्थी विभक्तेः प्रयोगः कृतः। वस्तुतः अत्र नयः अध्याहारं विधाय चतुर्थी विभक्तेः प्रयोगः कृतः, अथवा स्यन् विकरणस्य अविवक्षितत्वेन तृणाय मत्वा इति भट्टिप्रयोगः संगच्छते। न त्वां तृणाय मेने इति वाक्यस्य साधुत्वं प्रदर्श्यते। अत्र सूत्रे स्यन्निर्दिष्टस्य मन्धातोः उपदेशः कृतः, एवं च स्यन् दिवादेः उपलक्षणमात्रम्, अर्थात् न केवलं सार्वधातुकस्य ग्रहणम् अपितु आर्धधातुकस्य लिट् लकारस्यापि ग्रहणं स्यात्। अतः लिट् लकारे मन्धात्वर्थ क्रिया निरूपितस्य कर्मणः चतुर्थी भवति, एवं च न त्वां तृणाय मेने इति प्रयोगः साधुः। न त्वां तृणं मन्वे इत्यत्र चतुर्थ्यभावः प्रदर्श्यते। न त्वां तृणं मन्वे अहम् इति वाक्ये तनादिगणीयः मन्धातुः वर्तते। केवलं दिवादिगणीय मन्धातु योगे एव चतुर्थी भवति। अतः तनादिमनुधातु योगे चतुर्थी न भवति, किन्तु कर्मणि द्वितीया इति द्वितीया भवति। नौ काक अन्न शुक शृगाल वर्येषु इति एकं वार्तिकं वर्तते। अस्य वार्तिकस्य अर्थः उपस्थाप्यते। प्रकृतसूत्रे अप्राणिषु पदसामर्थ्यात् न त्वां स्वानं शूने वा मन्ये इति वाक्यस्य उपपत्तिः न संभवति, यतोहि प्रकृतवाक्ये प्राणिरूपकर्मणा तिरस्कारः गम्यते। अतः अप्राणिषु इति पदम् अपनीय नौ काक अन्न शूक शृगाल वर्जितेषु इति वाच्यम् इति वार्तिकं स्वीकृतम्। अर्थात् नौ काक अन्न शूक शृगाल इति पञ्चशब्दान् विहाय मन्यधातोः कर्मणि चतुर्थी स्यात् इति वार्तिकार्थः। तेन न त्वां श्वानं शुनि वा मन्वे इति प्रयोगः साधु। एवं प्रकारेण सूत्रं व्याख्यातम्। अधुना पाठस्य सारांशः उपस्थाप्यते। मन्यकर्मणीति विधिसूत्रम्। अनेन सूत्रेण विकल्पेन चतुर्थी विधीयते। अत्र अनादरशब्दस्य तिरस्कारार्थः। अत्र स्यनानिर्देशात् दिवादिगणीय धातुः गृह्यते, तनादिगणीय मनधातुः न गृह्यते। अतः न त्वां तृणं मन्वे इत्यत्र द्वितीया भवति इति सम्।